इदम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः ललितमोहनः तिवारी। मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य अबुजानगरे नाइजीरिया देशस्य राष्ट्रपतिना बोला अहमद टिनुबू इत्यमुना साकं मन्त्रणां करिष्यति। महाराष्ट्र झारखण्ड राज्ययोः विधानसभा निर्वाचनाय केवलं 2 दिने एव अवशिष्टौ स्तः। अतः प्रचाराभियानमपि तीव्रगत्यां प्रचलति। रक्षानुसन्धान विकास संघटनेन ह्यः ओडिसा तटस्य समीपे डॉक्टर एपीजे अब्दुल कलाम द्वीपात् भारतस्य प्रथमं हाइपरसोनिक प्रक्षेपणास्त्रस्य सफल परीक्षणं कृतम्। केन्द्रीय वस्त्रमन्त्री गिरिराज सिंहः उक्तवान् यत् केन्द्र सर्वकारेण वस्त्र निर्माण उद्योगाय गतिं प्रदातुं विजन नेक्स्ट इति कार्यक्रमः आरब्धः। अपि च ऑस्ट्रेलिया जापान संयुक्त राज्य अमेरिका च देशे अद्य पुनः पुष्टीकृता यत् एते भारत प्रशांत क्षेत्रे भारत सागरीय निरीक्षणस्य प्रयासानां समर्थनं दातुं प्रतिबद्धः वर्तन्ते। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य अबुजानगरे नाइजीरिया देशस्य राष्ट्रपतिना बोला अहमद टिनुबू इत्यमुना साकं मन्त्रणां करिष्यति। श्रीमोदी नाइजीरियायाः 2 दिवसीय यात्रायै ह्यः रात्रौ अबुजानगरं सम्प्राप्तवान्। विगतेषु 17 वर्षेषु कस्यापि भारतीय प्रधानमन्त्रिणः प्रथमा इयं नाइजीरिया यात्रा विद्यते। प्रधानमन्त्री मोदी राष्ट्रपतिः टिनुबू इत्येषः च नाइजीरिया भारतदेशयोः मध्ये रणनीतिक सहभागित्वस्य समीक्षां समाचरिष्यतः। अथ च द्विपक्षीय सम्बन्धान् अग्रे वर्धयितुं विविधेषु अवसरेषु चर्चां करिष्यतः। वार्तानन्तरम् अनेकेषु सन्धिपत्रेषु हस्ताक्षरस्य सम्भावनापि वर्तते। एतदनन्तरं प्रधानमन्त्री नाइजीरियायां भारतीय प्रवासिभ्यः सम्बोधनमपि करिष्यति। नाइजीरिया देशः प्रधानमन्त्री मोदी इत्यस्य कृते ग्रांड कमांडर ऑफ द ऑर्डर ऑफ द नाइजर इत्यस्य सम्मानं प्रदत्तः। सः द्वितीयः विदेशीयः गणमान्यः भविष्यति यः एतत् सम्मानं लब्धः। अस्मिन्नेव पूर्वे 1929 वर्षे राज्ञी एलिजाबेथ इत्यस्याः कृते सम्मानमिदं प्राप्तवती आसीत्। तदनु श्वः श्रीमोदी राष्ट्रपतिना लुईस इनासियो लूला दा सिल्वा इत्यनेन आयोक्ष्यमाणे G20 शिखरसम्मेलने भागग्रहणाय 2 दिवसीय यात्रार्थं ब्राजील देशस्य रियो डी जेनेरियो नगरं प्रति यास्यति। ध्यातव्यमस्ति यत् भारतं ब्राजील दक्षिण अफ्रीका देशाभ्यां सह G20 इत्यस्य शिखरसम्मेलनस्य भागमस्ति। अपि च प्रचल्यमाणस्य G20 शिखरसम्मेलनस्य चर्चासु सक्रियत्वेन योगदानं प्रददाति। कार्यक्रमावधौ प्रधानमन्त्री विभिन्नेषु वैश्विक प्रसंगेषु भारतस्य स्थितिं प्रकटयिष्यति। भारतेन आयोजिते वॉयस ऑफ द ग्लोबल साउथ इत्यस्मिन् शिखरसम्मेलनेऽपि चर्चां विधास्यति। तृतीय अन्तिमे च यात्रायाः सोपाने प्रधानमन्त्री अस्य मासस्य 19तः 21 दिनाङ्कं यावत् गुयाना देशाय यास्यति। महाराष्ट्र झारखण्ड राज्ययोः विधानसभा निर्वाचनाय केवलं 2 दिने एव अवशिष्टौ स्तः। अतः प्रचाराभियानमपि तीव्रगत्यां प्रचलति। महाराष्ट्रे नवम्बर मासस्य 20 दिनाङ्के एकस्मिन् चरणे एव निर्वाचनं भविष्यति। राज्ये 88,200 विधानसभा आसनानां कृते 37,100 यावत् अभ्यर्थिनः भाग्यस्य परीक्षणं करिष्यन्ति। तेषु 1,70,700 यावत् पुरुषाः 63,300 महिलाः अभ्यर्थिनः च सन्ति। महिला प्रतिनिधीनां कृते अस्य निर्वाचनस्य विशिष्टं महत्त्वं वर्तते। अवधेयं वर्तते यत् महाराष्ट्रस्य विधानसभायाः कृते महिलानां सहभागितायाः समृद्धः इतिहासः अस्ति। 57,000 वर्षे विधानसभायाः आरम्भे 61,400 यावत् महिलाः निर्वाचिताः। तासां राज्यस्य राजनैतिक परिदृश्ये महत्त्वपूर्णं योगदानम् अस्ति। झारखण्डे द्वितीय चरणस्य विधानसभा निर्वाचनस्य प्रचारः श्वः सायं समाप्तः भविष्यति। मतदातॄन् आकर्षयितुं विभिन्न राजनैतिक दलानां नेतारः सर्वविध प्रयासरताः सन्ति। बोकारो मण्डलस्य गोमियायाम् एकां नैर्वाचनिक जनसभां सम्बोधयन् भाजपायाः अध्यक्षः JP नड्डा झारखण्डे असीमित भ्रष्टाचाराय कुशासनाय च हेमंत सोरेनम् आरोपितवान्। गोमिया के साथ हेमंत सोरेन ने सौतेला व्यवहार किया है। यहाँ पर बिजली में कटौती की, पानी की व्यवस्था को सुचारू रूप से नहीं चलाया और आपके साथ छल किया, धोखा दिया। अपरपक्षे झामुमो दलस्य वरिष्ठ नेता मुख्यमन्त्री च हेमंत सोरेनः अपि भाजपा दले आरोपं कृतवान्। दुमकायां निर्वाचनसभां सम्बोधयन् श्रीसोरेनः अवदत् यत् भाजपा दलं जनान् मुख्यविषयेभ्यः विमुखीकर्तुं प्रयासं करोति।
मेरे विरुद्ध झूठा आरोप लगा कर मुझे आपके लिए काम करने से रोका गया, लेकिन फिर भी हम लोगों ने हार नहीं मानी। आज 2-2.5 साल में हम लोगों ने इतना काम किया है कि ये 20 सालों का भी एक भी काम ये नहीं गिना सकते। हेमंत बिस्व शर्मा, चंपाई सोरेन इत्यादयः अनेके भाजपा नेतारः एनडीए प्रत्याशिनां समर्थने सभायां सम्बोधनं कुर्वन्तः सन्ति। झारखण्डस्य विभिन्नेषु भागेषु कांग्रेस राजद अजसु वामपक्षीय दलानां च नेतारः सभाः प्रदर्शनानि च कुर्वन्ति। मतदानस्य द्वितीयान्तिमः चरणाय मतदानं नवम्बर मासस्य 20 दिनाङ्के भविष्यति। अस्यैव मासस्य 23 दिनाङ्के मतगणनापि भविष्यति। डीआरडीओ इति रक्षा अनुसंधान विकास संघटनेन ह्यः ओडिशा तटस्य समीपे डॉक्टर एपीजे अब्दुल कलाम द्वीपात् भारतस्य प्रथमं हाइपरसोनिक प्रक्षेपणास्त्रस्य सफल परीक्षणं कृतम्। अस्य प्रक्षेपणास्त्रस्य निर्माणं सशस्त्रसेनायाः कृते 1500 किलोमीटर परिमितात् अधिकपर्यन्तं विविधानि पेलोड आदि वहनार्थं निर्मितम् अस्ति। रक्षामन्त्री राजनाथ सिंह सामाजिक सञ्जालीय सन्देशे उड्डयन परीक्षणस्य ऐतिहासिक उपार्जनस्य वर्णनं कृतवान्। उक्तं च यत् एतेन भारतम् एतादृशानां महत्वपूर्णानाम् उन्नतानां च सैन्य प्रौद्योगिकीनां क्षमतायुक्तानां शीर्षराष्ट्राणां समूहे स्थापितवान्। सः सफल विमान परीक्षणाय डीआरडीओ सशस्त्रसेनाम् उद्योगं च अभिनन्दितवान्। श्रीलंकादेशे श्वः राष्ट्रपतिः सचिवालये राष्ट्रपतिः अनुराग कुमार दिसानायके इत्यस्य उपस्थितौ सर्वकारस्य नवमन्त्रिमण्डलस्य शपथग्रहण समारोहः भविष्यति। श्रीलंकादेशस्य स्थानीय वार्तावाहिन्यानुसारि राष्ट्रपतिः 23 सदस्यीयं मन्त्रिमण्डलं नियोजयितुं योजनां विधास्यते, यत्र रक्षावित्तयोः प्रमुखविभागाः स्वनेतृत्वे स्थापिताः सन्ति। वार्तावाहिन्यानुसारं डॉक्टर हरिणी अमरासूर्या पुनः प्रधानमन्त्रीरूपेण नियुक्तः भविष्यति। विजिता हेराथः विदेशमन्त्रीरूपेण एव नियुक्तः भविष्यति। ऑस्ट्रेलिया, जापान, संयुक्त राज्य अमेरिका च देशे अद्य पुनः पुष्टीकृतः यत् एते भारत प्रशान्त क्षेत्रे भारतसागरीय निरीक्षणस्य प्रयासानां समर्थनं दातुं प्रतिबद्धः वर्तन्ते। अद्य ऑस्ट्रेलियायाः डार्विन नगरे 14तमे त्रिपक्षीयोपवेशनं सञ्जातम्। अस्मिन्नोपवेशने ऑस्ट्रेलियायाः उपप्रधानमन्त्री रक्षामन्त्री रिचर्ड मार्लेस, जापानदेशस्य रक्षामन्त्री नक्तानी ज़ैन अथ च अमेरिकीय रक्षासचिवः लॉयड ऑस्टिन भागं गृहीतवन्तः। अस्मिन् उपवेशने एभिः सागरीय निरीक्षणे सहयोगं दातुं भारतस्य महत्वपूर्णां भूमिकां प्रतिपादितवन्तः। केन्द्रीय वस्त्रमन्त्री गिरिराज सिंह उक्तवान् यत् केन्द्रसर्वकारेण वस्त्रनिर्माण उद्योगाय गतिं प्रदातुं विजन नेक्स्ट इति कार्यक्रमः आरब्धः। अद्य चेन्नई नगरे एनआईएफटी इति राष्ट्रिय फैशन प्रौद्योगिकी संस्थाने समीक्षोपवेशनानन्तरं वार्ताहरैः सह संवादे सः अवदत् यत् भारते वस्त्रनिर्माण उद्योगस्य मूल्यं $670 अर्बुद पर्यन्तं वर्धितम् अस्ति। महिलानाम् एशियाई चैम्पियन्स् ट्रॉफी हॉकी इति प्रतिस्पर्धा अद्य बिहारस्य राजगीर हॉकी क्रीडाङ्गणे भारत जापान दलयोः मध्ये प्रचलति। ध्यातव्यमस्ति यत् इयं प्रतिस्पर्धा भारतीय समयानुसारं पादोन 5 वादने समारब्धः। मुख्यवार्ताः पुनरेकवारम्। प्रधानमन्त्री नरेन्द्र मोदी अद्य अबुजानगरे नाइजीरिया देशस्य राष्ट्रपतिना बोला अहमद टिनुबू इत्यमुना साकं मन्त्रणां करिष्यति। महाराष्ट्र झारखण्ड राज्यो विधानसभा निर्वाचनाय केवलं 2 दिने एव अवशिष्टौ स्तः, अत प्रचाराभियानं तीव्रगत्यां प्रचलति। रक्षानुसन्धान विकास संघटनेन ह्यः ओडिशा तटस्य समीपे डॉक्टर एपीजे अब्दुल कलाम द्वीपात् भारतस्य प्रथमं हाइपरसोनिक प्रक्षेपणास्त्रस्य सफल परीक्षणं कृतम्। केन्द्रीय वस्त्रमन्त्री गिरिराज सिंह उक्तवान् यत् केन्द्रसर्वकारेण वस्त्रनिर्माण उद्योगाय गतिं प्रदातुं विजन नेक्स्ट इति कार्यक्रमः आरब्धः। अपि च ऑस्ट्रेलिया, जापान, संयुक्त राज्य अमेरिका च देशे अद्य पुनः पुष्टीकृता यत् एते भारत प्रशान्त क्षेत्रे भारत सागरीय निरीक्षणस्य प्रयासानां समर्थनं दातुं प्रतिबद्धः वर्तन्ते। इति वार्ताः।